पूर्वभूः श्रीमदानंदतीर्थ भगवत्पादाचार्य गुरुभ्यो नमः। श्री वेदव्यासाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिं। हरये नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः इति वर्तते। अव्ययशब्दस्य अर्थः कः? अव्ययः नाम न विद्यते व्ययः यस्य सः अव्ययः। अव्ययः इत्यस्य अर्थः कः? यस्य नाशः न भवति सः अव्ययः इति संस्कृते उच्यते। किम् अस्माकं नाशः वर्तते वा? अस्माकं परितः ये पदार्थाः सन्ति तेषां नाशः वर्तते वा? वर्तते। चिन्तयतु, मम नाशः वर्तते वा? मम नाम इदानीं देहस्य नाशः वर्तते, परन्तु आत्मनः नाशः नास्ति। एवञ्च अनित्यत्वं देहहानिः दुःखप्राप्तिः अपूर्णता नाशश्चतुर्विधः प्रोक्तः तदभावो हरेः सदा इति वर्तते। आचार्यैः उच्यते there are 4 types of nasha. One is anityatvam, anantaram dehahanihi, the perishing of this body, and anityatvam dehahanihi dukkha praptihi, miseries, having miseries, and dukkha praptihi apurnata, अपूर्णत्वं तदपि एकविध नाशः एव इति उच्यते। इदानीम् अस्माकं किम् अस्ति? अयं जीवः नित्यः वर्तते, अतः जीवस्य अनित्यत्वं नास्ति। परन्तु अनित्यत्वं नास्ति। देहहानिः वर्तते वा? हाँ, वर्तते। अनित्यत्वं देहहानिः वर्तते। दुःखप्राप्तिः वर्तते वा? Jivasya, yes, that we are experiencing a lot of miseries, lot of sorrows. So, dukkha praptihi vartate. Anityatvam dehahanihi dukkha praptihi evam apurnatvam. Apurnatvam vartate va Padmavati? Purna rupena apurnatvam asmakam vartate. Navayam gunaihi purnaha. सर्वे गुणाः न सन्ति अस्मासु। एकोपि गुणः पूर्णरूपेण नास्ति। इदानीं किञ्चित् गुणः आगच्छति, अन्यस्मिन् क्षणे सः गुणः अपि अपगच्छति। Tolerance. The tolerance will stay in our mind or in our soul a little bit, that's all. After that we will lose our tolerance. So ekopi gunaha purna rupena asmasu nasti. Ataha deshataha purnatvam vartate va? Naiva. Idanim aham acharyaha kutra asmi? Etasmin asane aham asmi. Sarvatra aham asmi va? Nasmi. भारतदेशे बेंगलूर नगरे अत्र उत्तरहल्ली इति उच्यते। अत्र एकस्मिन् गृहे एकस्मिन् आसने अहम् अस्मि। किं रष्या देशे अस्मि वा? अहं नास्ति। अतः देशतः अपूर्णत्वं वर्तते, कालतः अपूर्णत्वं वर्तते। सर्वेषु कालेषु अहं न, मम डेट ऑफ बर्थ, we are telling our date of birth. Before that we were not there. So kalataha purnatvam nasti.
देशतः पूर्णत्वं नास्ति, गुणतः पूर्णत्वम् अस्माकं नास्ति. अतः there are 4 types of nasha for everybody, for every jiva, every things also. So in that we are having one type of anashatva, that is jivaha nashaha nabhavati tavadeva. Parantu bhagavataha katam asti, bhagavataha vyayaha asti va. Bhagavataha 4 types of vyaya is not in Bhagavan Krishna. Bhagavat samipe yah kopi nashaha nasti, saha atma nityaha vartate. Evam dukkha praptihi asti va bhagavataha nasti. Dukkha praptihi bhagavataha nasti. Krishnasya nasti va dukkha praptihi nasti. Anantaram anityatvam dehahanihi na asti va dehahanihi nasti. Kutaha bhagavataha kidrishaha dehaha vartate. Jnananandamaya dehaha vartate. Asmakam panchabhautika dehaha vartate. Bhagavataha panchabhautika dehaha nasti. Saha jnananandamaya dehaha. Ataha bhagavataha dehatopi nashaha nasti. Asmakam punaha dehataha nashaha vartate. Bhagavataha dehatopi nashaha nasti. Idanim yatkinchit pashyamaha etadasti kimapi etad vastu etad nashyati atra jivaha nasti antaha etadapi nashyati. Ataha एवं सर्वे पदार्थाः नश्यन्ति. अस्माकं देहोपि नष्टो भवति, परन्तु कृष्णस्य देहः नष्टो न भवति. तस्य देहोपि ज्ञानानन्दमयः. न खलु भगवतः प्रकृतो जातु देहः इत्युच्यते. कदापि कृष्णस्य अस्माकं यथा प्राकृत देहः वर्तते तादृश प्राकृत देहः कृष्णस्य नास्ति. ज्ञानानन्दमय देहः वर्तते. अतः अनित्यत्वं नास्ति. सः सर्वदा नित्यः. नित्यो नित्यश्चेतनश्चेतनानाम् इति श्रुतिः भगवतः सर्वदा नित्यत्वम् उच्यते. नित्यो नित्यः चेतनश्चेतनानाम् इति. चेतनानां यत् नित्यत्वं वर्तते तदपि नित्यत्वं भगवदधीनम् अस्ति. भगवानेव नित्यम् एतद् भवतु इति संकल्पितवान्. अतः तद्वस्तु नित्यम् अभूत्. भगवतः अनित्यत्वं नास्ति. अनित्यत्वं देहहानिः नास्ति. दुःखप्राप्तिः भगवतः नास्ति. अपूर्णत्वमपि भगवतः नास्ति. कृष्णः कुत्र वर्तते? सर्वत्र अपि कृष्णः वर्तते. किं रष्या नगरे कृष्णः नास्ति वा? पद्मावती, रष्या नगरे अस्ति भोः, सर्वत्र अस्ति. अस्माकं भ्रान्तिः अत्र अस्ति तत्र नास्ति. एवं चेत् त्रिविक्रमः इदानीं वदतु, भवद्भिः वृन्दावनप्रदेशं प्रति अथवा भारतदेशं प्रति कुतः आगम्यते? Why that you are all coming to the India to take darshana of Sri Krishna? Is Krishna is not in Russia? Satsanga praptihi artham. Naiva, tadu astu, tadu bhavatu nama. Idanim, is Krishna is in Russia or not? He is there or in Russia? Sarvatra. यदि सर्वत्र न भवति तर्हि तस्य देशतः अपूर्णत्वं भवति. He is everywhere, but we don't see him. but सर्वत्र देवः वर्तते. तस्य उत्तरं किं? साधूनां सज्जनानां समागमार्थम् आगमनं तद् मास्तु. यदि त्रिविक्रमस्य समीपे, if that you are having 100 more 1000 crores rupees, then
hundreds of sadhus will come to Russia only, then you can meet there only. Sadhunam samagamaha tatrapi bhavati. Tatha nasti. Vrindavana pradeshe अथवा मथुरा प्रदेशे कृष्णस्य सन्निधान विशेषः वर्तते. विशेष रूपेण कृष्णः तत्र सन्निहितो वर्तते. तत्र अस्माकं भक्तेः आधिक्यं भवति. इदानीं रष्या देशे कथम् अस्ति I don't know, but in India that we are in my house also we are having the kitchen, bedroom, toilet, hall, and as well as like that we are having a devara a room for God, that is Deva Mandiram. Tadapi vartate. Idanim अस्माकं गृहे अत्यंतं समीचीनं प्रकोष्ठं किं देवमन्दिरम्. बेड रूम नास्ति वा न वर्तते. किचन अस्ति वा वर्तते. टॉयलेट अस्ति वा वर्तते. परन्तु अत्यंतं प्रशस्तं किम् अस्माकं गृहे देवमन्दिरम्. तद्वदेव समग्र विश्वे सर्वत्रापि कृष्णः वर्तते. परन्तु देवमन्दिरम् इव वर्तते भारतदेशः. रष्या देशः किचन, अमेरिका देशः बेडरूम, यूरोप देशः बेडरूम, लाइक दैट भारत देशः देवस्य प्रकोष्ठम्. अतः अत्र सन्निधान विशेषः वर्तते. अत्रैव श्रीकृष्णः अवतारं स्वीकृतवान् इति दृष्ट्या अत्र श्रीकृष्णस्य सन्निधानं विशेषरूपेण वर्तते. अतः अत्र आगम्यते. अत्र मनसः शुद्धिः अत्यधिकतया जायते. कृष्णस्य अनुग्रहः अत्र अत्यधिकतया भवति इति दृष्ट्या अत्र सर्वैः आगम्यते. तद्वदेव. अतः सर्वत्रापि कृष्णः वर्तते वा न वा? वर्तते. अतः अपूर्णत्वं कृष्णस्य नास्ति. एवञ्च he is not perishable in four folds also. अनित्यत्वं, देहहानिः, दुःखप्राप्तिः, अपूर्णता यः कोऽपि नास्ति. अतः श्रीकृष्णः विष्णुसहस्रनामे श्रीकृष्णः उक्तः किमिति? अव्ययः. न विद्यते व्ययः केनापि प्रकारेण तस्य व्ययः नाशः न विद्यते. अतः सः अव्ययः इति उच्यते. अस्माकम् अव्ययः इति नाम वर्तते वा? नास्ति. कुतः? व्ययः वर्तते. अतः भगवत् समीपे सम्पत् वर्तते, ऐश्वर्यं वर्तते. भगवत् समीपे यद् ऐश्वर्यं वर्तते तद् नष्टं भवति वा? ऐश्वर्यं न नष्टं भवति. अस्माकं समीपे धनं वर्तते, तद् नष्टं भवति. गृहं वर्तते, नष्टं भवति. पत्नी वर्तते, पुत्राः वर्तन्ते, सर्वे कदाचित् नष्टाः भविष्यन्ति. परन्तु कृष्णस्य समीपे यद्यद् वर्तते तत् कदापि नष्टं न गच्छति. अतः सः अव्ययः इति उच्यते. न व्ययः अतः इति विष्णुसहस्रनाम स्तोत्रे अव्ययः पुरुषः साक्षी इति उच्यते. अतः सः अव्ययः इति उक्तवान्. इदानीं भगवद्गीतायाः किञ्चित् कथनम्. ओके. कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्त्वकर्मणि. एतदत्यन्तं श्रेष्ठतमः अयं श्लोकः. साक्षात् श्रीकृष्णः अस्मान् प्रत्येव वदति कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्त्वकर्मणि. इदानीं किम् उच्यते? कर्मण्येव अधिकारस्ते मा फलेषु
फलेषु इत्यत्र फलपदं फलकामनां बोधयति। एवञ्च फलस्य यः कामः वर्तते, फलविषय इच्छा या वर्तते, तस्याम् इच्छायाम् अस्माकम् अधिकारः नास्ति। कर्मण्येव अधिकारस्ते। Do your duty first, that you are having the adhikara in doing karma only, and you do not have any adhikara in getting the fruit. फले अस्माकम् अधिकारः नास्ति, फलकामनायाम् अधिकारः नास्ति अस्माकम्। कर्मण्येव अधिकारस्ते, कर्मणि एव अस्माकम् अधिकारः। Doing our duties, there only that we are having our adhikara, our capacity, our samarthyam, our adhikarah tatraiva vartate. Phalavishaye asmakam adhikarah nasti means if I is maya etat karma kriyate, etat कर्म करणानन्तरं किं फलम् अस्ति, तत्फलम् अवश्यं तत्फलं भवितव्यमेव इति अस्माभिः वक्तुं न शक्यते। कुतः? फले अस्माकम् अधिकारः नास्ति। फलं कः ददाति? भगवान् ददाति। Do your duty first, there only that you are having that type of capacity only. अनन्तरं फलविषये चिन्ता मास्तु। फलं कः ददाति? भगवान् ददाति। अतः फलकामनां न करोतु मा फलेषु कदाचन मा कर्म फलहेतुर्भूः। अनन्तरम् अतः कर्म एव अस्माभिः कार्यं भवति, न तु कामना अस्माभिः कार्या। कर्म कुतः करणीयम् इति चेत् श्रुतिः एवं वदति, उपनिषत्सु एवम् उक्तं। किम् इति? कुर्वन्नेव ह्यः कर्माणि जिजीविषेत् शतं समाः इति। One should do his duty in his lifetime. That is, Upanishad says, कर्मण्ये कुर्वन्नेव ह्यः कर्माणि जिजीविषेत् शतं समाः इति। कर्म करणीयम् इति तत्र विशेषरूपेण उपनिषत् अस्माकं प्रति आज्ञां ददाति, आदेशः ददाति। परन्तु कर्मणः यत् फलं वर्तते तद्विषये अस्माकम् अधिकारः नास्ति। No, I done this work, but I didn't get the fruit. Why? It should be. No. तत्र अस्माकम् अधिकारः नास्ति इति उच्यते। अतः तथा च कामनानुवादेन अत्र मा कर्म फलहेतुः मा ते संगोस्तु अकर्मणि, अकर्मणि ते संगः मा अस्तु, मा अस्तु। अकर्मणि, no. If there is no fruit, then I do not want to do this karma. No, not like that. One should do his karma. Upanishad vadati, ataha karma karaniyameva phalam asmadadinam na bhavati. Yadi phale yadi ichcha asmaभिः क्रियते, फल कामनायां यदि अधिकारः वर्तते इति चिन्त्यते, तर्हि किं भवति? इदानीं कश्चन विद्यार्थी वर्तते। इदानीं सः विद्यार्थी किं कृतवान्? सम्यक् अध्ययनं कृतवान्। अनन्तरं किं चिन्तितवान्? मम तत्र कक्ष्यायां प्रथमस्थानम् आवश्यकम् इति चिन्तितवान्। तत् मम फलं तदवश्यकं भवेदेव इति फलविषये सः कामनां कृतवान्, प्रयत्नमपि कृतवान्, सम्यक् लिखितवान्। परन्तु किम् अभूत्? कक्ष्यायां प्रथमस्थानं न लब्धं, द्वितीयं स्थानं लब्धम्।
यदि फलविषये यदि अत्यन्तम् इच्छा यदि क्रियते, यदा तत्फलम् अस्माकं प्रति न उपलभ्यते तदानीं किं भवति? जीवने अस्माकं जुगुप्सा भवति. That's why that so many persons are getting suicide, because hey idam phalam mama bhavitavyameva iti taihi ichha kriyate तथा अतः न करणीयम्. अस्माभिः कर्म क्रियते तावदेव. We are totally related with karma only, so that I will do my duty. That's all. ये फल विषये अस्माकं चिंता नास्ति. फलं कः ददाति? भगवान् ददाति. इदानीं भगवतः इच्छा नास्ति, अतः इदानीं न दत्तवान्, पुनः कालान्तरे सः ददाति एव इति मनसि कृत्वा पुनः कर्म करणीयं भवति. यदि इदं फलं मम भवेदेव इति यदि आग्रहः क्रियते, यदि तादृशं फलं यदि न उपलभ्यते तर्हि अस्माकं जीवने जिगुप्सा भवति, जीवने इच्छा नश्यति, कर्म इच्छा नश्यति. अतः तथा मास्तु इति कृष्णः वदति. फल अनन्तरं यद्यद् अस्माभिः इदं फलं भवितव्यम् इति अस्माकम् अधिकाररूपेण यदि उच्यते तत्फलं न उपलभ्यते लोके कस्यापि न उपलभ्यते. अतः इदानीम् अहं चिन्तयामि, अहं रष्यां प्रति गच्छामि, तत्र पाठादिकं करोमि, मम तत्र 1 crore rupees उपलभ्यते, अतः अहं रष्यां प्रति गच्छामि इति यदि अहं तथा मनसि कृत्वा यदि अहम् आगमिष्यामि, तर्हि यदि न उपलभ्यते तर्हि मम किं भवति? जीवने जिगुप्सा भवति, जीवने क्लेशः भवति, वेदना भवति. अतः नैव मया तत्र गम्यते, पाठः क्रियते, बोधनं क्रियते. यदि श्रीकृष्णस्य इच्छा वर्तते तर्हि यत्किंचित् सः ददाति, तावदेव. एतावत् भवितव्यमेव इति इच्छा तद्विषये न करणीया. यदि क्रियते अनन्तरं यदि तत्फलं न उपलभ्यते तर्हि महती चिंता आवृणोति अस्माकं मनः. अतः तथा न करणीयम्. अतः अत्र उच्यते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्त्वकर्मणि. अनन्तरम् अत्र कृष्णः वदति, एवं चेत् अहं कर्म न करोमि, अहं कर्म न करोमि, फलमपि मास्तु, कर्म अपि न करोमि इति कर्मत्यागः अस्माभिः न करणीयः. कुतः? तत्र अस्माकम् अधिकारो नास्ति. Because that Upanishad says kurvannevaiha karmani. If you are taking birth in the earth, then you should do your duty here. That is your duty, that you must do. अतः अहं कर्मापि न करोमि, फलमपि मास्तु, किमपि मास्तु इति तूष्णीभावः न भवेत्. तदेव उच्यते सर्वत्रापि, तदेव उच्यते. पद्मावती पश्यतु किम् उच्यते इति शास्त्रेषु. यदि इदानीम् अहमस्मि, इदानीम् सुरेशाचार्यः अहमस्मि, इदानीम् अहं पाठं कर्तुम् अहं समर्थः, इदानीम् अहं पाठमपि करोमि. एवं मम कापि चिंता नास्ति, इदानीं पाठं करोमि. यदि भवद्भिः पाठः मास्तु, कुतो वा तस्य पठनं करणीयम् इति उदासीनभावः यदि स्वीक्रियते तर्हि शास्त्रेषु एतादृश उदासीनभावस्यापि अवकाशः नास्ति. इदानीं भवती वदति, अहम् इदानीं चिन्तयतु, सम्यक् चिन्तयन्तु त्रिविक्रमदासः,
अहम कृष्णस्य निंदां न करोमि, येसुक्रिस्तस्य निंदां न करोमि, अहम कृष्णस्य प्रशंसां न करोमि, यः कोऽपि पुरुषं प्रति प्रशंसामपि न करोमि, मम गृहं वर्तते, अहम धनं सम्पादयामि, सम्यक् भोजनं करोमि, मम कृष्णोऽपि मास्तु क्रिस्तोऽपि मास्तु यः कोऽपि मास्तु, अहम केवलम् अहम सम्पादनं करोमि, धनस्य सम्पादनं करोमि, यावदावश्यकं तावत् भोजनं करोमि, इतस्ततः अटनं करोमि, एवं चेत् कस्यापि निन्दनम् अपि अहं न करोमि इति यदि चिन्ता वर्तते, एतादृश चिन्तायाः शास्त्रे अवकाशः नास्ति। अहं कस्यापि निन्दां न करोमि, येसुक्रिस्तमपि अहं न निन्दामि, कृष्णमपि निन्दां न करोमि, कस्यापि निन्दां न करोमि इति तूष्णीभावः, औदासीन्यं मया स्वीक्रियते। इदानीं कथं पापं भवति? कृष्णस्य यदि निन्दां करोमि तर्हि पापं भवति, भगवद्गीतायाः निन्दां यदि करोमि अहं पापं भवति। अहं किमपि न करोमि, निन्दामपि न करोमि, प्रशंसामपि न करोमि, भवतां समीपे एव अहं न आगच्छामि, अहं धनस्य सम्पादनं करोमि, प्रतिदिनम् आहारं स्वीकरोमि, सुखेन अहं शयनं करोमि, तावदेव करोमि इति भावनां कर्तुं शास्त्रे अवकाशो नास्ति। यतः शास्त्रं पृच्छति, किं पृच्छति पद्मावती? इदानीं शास्त्रं त्रिविक्रमदासः भवन्तं नतालिया एवं पृच्छति शास्त्रं, किं तव देहः वर्तते वा न वा? वर्तते। देहः सुन्दरः वर्तते वा न वा? वर्तते। चक्षुः वर्तते वा न वा? नासिका वर्तते वा न वा? कण्ठः, वदनं, हस्तः सर्वं वर्तते वा न वा? हाँ, सर्वं वर्तते। हाँ, एतत् सर्वं केन दत्तं? यानि अंगानि अस्माकं देहेषु वर्तन्ते, अयं देहः यः वर्तते, एतत् सर्वं भगवता दत्तम्। अतः भगवान् यद् वदति तद् करणीयमेव इति शास्त्रं वदति। इदानीं चिन्तयतु पद्मावती, प्रायः मम ज्ञानं नास्ति, रष्या देशे किं कर्मकराः उपलभ्यन्ते वा? गृहे स्वयं करणीयं वा अथवा अन्यैः कारयितुं शक्यते वा? अन्यान् नियोजयितुं शक्यते वा गृहे? Работники наемные. Есть ли у вас? नास्ति वा तथा? नैव, गृहस्य कर्मकरणार्थम् अन्येषां नियोजनं भवति वा न वा? न, प्रायः न. प्रायः नास्ति वा तथा? केवलं धानिकाः ये अत्यन्तधानिकाः तेषां गृहेषु वर्तन्ते. अन्येषाम्, इदानीं मम गृहे इदानीम् अहं किमपि न करोमि। इदानीम् अत्र भारतदेशे कथमस्ति, इदानीम् अस्माकं शुद्धीकरणं, प्रतिदिनं शुद्धीकरणम्, अनन्तरं वस्त्राणां क्षालनं, सर्वस्य कृते कर्मचराः भविष्यन्ति। न वयं कुर्मः, अत्र किमपि अस्माभिः न क्रियते। अतः परन्तु इदानीम् अहम् एतत् कुतः वदामि इति चेत्, अहं कर्मकरं नियोजयामि, अहं धनं दत्वा, सः यदि कर्म न करोति अहं किं करोमि? कर्मकरं प्रति अहं भर्त्सनं करोमि, करोमि वा न वा? हाँ, तद्वदेव भगवान् किं कृतवान्? जीवं स्वीकृत्य तस्य सुन्दरं देहं दत्तवान्। एतदेव देहं भगवान् वदति, अहं तव कृते सुन्दरं देहं दत्तवान्। अतः वेदेषु यदुच्यते तत् भवता करणीयम्, अन्यथा मया अयं देहः त्वत्कृते दत्तः, तेन किं प्रयोजनम्? That you are not using your body in a particular way, then why should I give a very good deha for you?
भगवान् पृच्छति अतः उदासीनरूपेणापि अस्माभिः स्थातुं न शक्यते इति शास्त्रस्य निर्णयः। अहं कस्यापि निन्दां करोमि, येन केनापि साकम् अहं कलहं न करोमि, कोलाहलं न करोमि, केवलम् अहमेव भवामि। ध्यानं करोमि वा? न ध्यानं करोमि, न करोमि। कृष्णस्य स्तोत्रं करोमि वा? नैव, किमपि न करोमि, केवलं धनस्य सम्पादनं करोमि, भोजनं करोमि। एतत् कृते शास्त्रे अवकाशः नास्ति। यदि देहः उपलब्धः वर्तते तर्हि अयं देहः समीचीनतया उपयोजनीयः। भगवद्ज्ञानसम्पादनार्थम् अस्य देहस्य उपयोगः करणीयः। अन्यथा भगवान् चिन्तयति अयं देहः एतस्मिन् जन्मनि मया अस्य जीवस्य अयं देहः दत्तः, परन्तु सम्यक् इमं देहं न सः उपयुक्तवान्, अतः पुनः आगामि जन्मनि अस्य जीवस्य एतादृश मनुष्यदेहं नाहं दास्यामि, किन्तु पशुदेहं दास्यामि, कृमिदेहं दास्यामि इति चिन्तयति। कुतः? वै? बिकास् वी डिडंट यूज इट। अतः यदा तदेव उच्यते दुर्लभं मानुषं जन्म तदप्यध्रुवमर्थदम्। प्रह्लादैः भागवते वारं वारम् एतदेव उच्यते, दुर्लभं मानुषं जन्म, मनुष्य जन्म इति यद्वर्तते एतत् अत्यन्तं दुर्लभम्। प्राणिदेहः यदि भवति तर्हि ज्ञानं सम्पादयितुं शक्यते वा? नैव। इदानीं मार्जारः वर्तते, यू नो अबाउट कैट और डॉग, whatever you ask to the dog, वो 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 वो, किम आहारः आवश्यको वा? वो वो वो, आहारः अनावश्यको वा? वो वो वो, किम वदति? सर्व निद्रा आगच्छति वा? वो वो वो, निद्रा न आगच्छति वा? वो वो वो, सर्वस्य अपि एकैव प्रक्रिया। अतः प्राणिनां देहे अस्माकं ज्ञानसम्पादनार्थम् अवकाशः नास्ति। यदा मनुष्यदेहः भवति तदानीं ज्ञानसम्पादनस्य विपुल अवकाशः वर्तते। यदि अयम् अवकाशः न उपयुज्यते तर्हि भगवान् चिन्तयति मया अयं सुन्दरः देहः दत्तः, अस्य बुद्धिशक्तिर्वर्तते, हस्तः वर्तते, सर्वमपि मया दत्तं, परन्तु अयम् उपयोगमेव न करोति, केवलं भोजनं करोति, निद्रां करोति। एतदर्थं पशुदेहः अस्य देयः आगामि जन्मनि इति मत्वा in the next janma he gives the pashu janma. अतः अस्माभिः अयं देहः विशेषरूपेण देहस्य उपयोगः करणीयः। कथम् उपयोगः? ज्ञानसम्पादने अस्य देहस्य उपयोगः भवति इति उच्यते। हरे नमः। श्रीकृष्णार्पणमस्तु। इदानीम् अहं मैंगलोर-नगरं प्रति गच्छामि। इदानीम् अर्धघण्टे, वितिन् हाफ् एन् अवर् I want to go Mangalore. Yes. हरे नमः। हरे नमः। हरे नमः। नमः। धन्यवादः। धन्यवाद।